ययोः सुखं करोत् शक्त्या बाहुभ्यामदितिर्धिया माता पुत्रं यथोपस्थे साग्निं बिभर्तु गर्भा भोगस्य करोत् यज्ञस्य भवेस्तः भवस्वा कृणुमङ्गदा यत्र छन्दसाङ्गे रस्पत्रभिञ्जति रुद्रास्मा कृणुमङ्गः ृण्वन्तानक्षिखो ध्रुवासि धारयामय प्रजागो सायस्तोधङ्गो मत्यगो सुवीर्यगो प्रजातान् यजमाना आदित्येनाष्टाङ्गिरं गृह्णाधिमान्तेन ददाङ्गिरस्तद कृता यथा मे मुख मन्मयय्योरिमग्नये गोत्रेभ्यः सम्प्रयच्छदभयानिति अथवस्ताधो वयं दुगायत्रेण छन्दसाङ्गिरस्वद्रात्वा धूमयं दैष्टमेन छन्दसाङ्गिरस्वनाधूमयं दोषेन छन्दसाङ्गिरस्वद्वित्वे त्वा देवा वै स्वानराधूमयं त्वानष्टमेन छन्दसाङ्गिरस्वरिन्द्रस्वाधूमयत्वङ्गिरस्वद्विष्टस्वाधूमयं वरुणस्ताधोपयस्वा देवी विस्तरे यावते पृथिव्या हस्तेऽङ्गिरस्तावती देवी विस्तरे व्यावते पृथिव्या हस्तेऽङ्गिरस्वदुःखे देवी विस्तरे व्यावते पृथिव्या तदस्तेऽङ्गिरस्वरवीन्द्रमुखे देवी विस्तरे यावते पृथिव्या।